संसारमोहनं गणेशकवचं विष्णुर्वाच। संसारमोहनस्यास्य कवचस्य प्रजापतिः ऋषिश्छन्दश्च बृहति देवो लम्बोदरः स्वयं। धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः सर्वेषां कवचानां च सारभूतम् इदं मुने। ॐ गं हुं श्रीगणेशाय स्वाहा मे पातु मस्तकं। द्वांत्रिशदक्षरो मन्त्रो ललाटं मे सदावतु। ॐ ह्रीं क्लीं श्रीं गमिति च सन्ततं पातु लोचनं। तालुकं पातु विघ्नेश सन्ततं धरणीतले। ॐ ह्रीं श्रीं क्लीमिति च सन्ततं पातु नासिकाम्। ॐ गौं गं शूर्पकर्णाय स्वाहा पात्वधरं मम। दन्तानि तालुकां जिह्वां पातु मे षोडशाक्षरः। ॐ लं श्रीं लम्बोदरायेति स्वाहा गण्डं सदावतु। ॐ क्लीं ह्रीं विघ्ननाशाय स्वाहा कर्णं सदावतु। ॐ श्रीं गं गजाननायेति स्वाहा स्कन्धं सदावतु। ॐ ह्रीं विनायकायेति स्वाहा पृष्ठं सदावतु। ॐ क्लीं ह्रीमिति कंकालं पातु वक्षस्थलं च गम्। करौ पादौ सदा पातु सर्वाङ्गं विघ्ननिघ्नकृत्। प्राच्यां लम्बोदरः पातु अग्नेयां विघ्ननायकः। दक्षिणे पातु विघ्नेशो नैऋत्यां तु गजाननः। पश्चिमे पार्वतीपुत्रो वायव्यां शङ्करात्मजः। कृष्णस्यांशचोत्तरे च परिपूर्णतमस्य च। ईशान्यामेकदन्तश्च हेरम्बः पातु चोद्भटः। अधोगणाधिपः पातु सर्वपूज्यश्च सर्वतः। स्वप्ने जागरणे चैव पातु मां योगिनां गुरुः। इति ते कथितं वत्स सर्वमन्त्रौघविग्रहं। संसारमोहनं नाम कवचं परमाद्भुतं। श्रीकृष्णेन पुरा दत्तं गोलोके रासमण्डले। वृन्दावने विनीताय मह्यं दीनकरात्मजः। मया दत्तं च तुभ्यं च यस्मै कस्मै न दास्यसि। परं वरं सर्वपूज्यं सर्वसङ्कटतारणं। गुरुम् अभ्यर्च्य विधिवत् कवचं धारयेत्तु यः। कण्ठे वा दक्षिणे बाहौ सोऽपि विष्णुर्न संशयः। अश्वमेधसहस्राणि वाजपेयशतानि च ग्रहेन्द्रकवचस्यास्य कलां नार्हन्ति षोडशीम्। इदं कवचं ज्ञात्वा यो भजेत् शङ्करात्मजं शतलक्षप्रजप्तोऽपि न मन्त्रसिद्धिदायकः। इति श्रीब्रह्मवैवर्ते शनैश्चरं प्रति विष्णुनोपदिष्टं संसारमोहनं गणेशकवचं सम्पूर्णम्।